भद्रं कर्ते ऋष्यजामदेवाः भद्रं पश्येमाक्षतिरजदत्ताः स्थिरैरङ्गैस्तुष्टुमांसस्तनोभिः विजयमदेवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं दत्तमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धत्तासि त्वमेव केवलं हर्तासि
त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मा सत्यं कृतं वच्मे सत्यं वच्मे अवक्तं वाम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवालोचानमवशिष्यम् अवपश्चात्ताद् अवपुरस्ताद् अवोत्तरात्ताद् अवदक्षिणास्ताद् अवचोद्धात्ताद् अवाधनास्ताद् सर्वतो मां पाहि पाहि वन्दाद् मान्नमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाप्यतेजोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो नित्यानवजोऽसि सर्वं जगदिदं दत्तो जायते सर्वं जगदिदं दत्तस्तिष्ठति सर्वं जगदिदं दयनगमेष्यति सर्वं जगदिदं बलिप्रत्येति त्वं भूमिरापोऽनुलोनिलोनतः त्वं दत्तानि वारात्पदानि त्वं गृहत्रयादीतः त्वमवस्थात्रयादीतः त्वं देहत्रयादीतः त्वं गानत्रयादीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनोऽध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमद्यस्त्वं वायुस्त्वं सौर्यस्त्वं चन्द्रमा त्वं ब्रह्मोऽर्थवस्वरो गणादीं पूर्वमुच्चार्यगणादीं तदनन्तरम् अनुस्वारपरगरः अर्थेन्दोऽसिरम् तारेण वृद्धम् एतत्तपमनुस्वरूपम् अकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्यरूपम् इन्दुरुत्तररूपम् नादसन्धानम् संहितासन्धिः श्रीकारणे च नित्या गणकविषिः निजृग्गायत्रे छन्दः ङ्गणपतये नमः एकनन्दाय विद्महे वक्रनन्दाय धीमहि तन्नो दन्दे प्रचोदयात् एकनन्दं चतुर्हस्तं पाशमङ्कुशधारिणं रथं जपरणं हस्तैर्विघ्राणं मोषकध्वजं रक्तं लम्बोदरं सोपगर्णकं रक्तवासं रक्तगन्धाचरिताङ्गं रक्तपुष्पैः सुबोधनम् भक्तानुतं जनं देवं जगत्कारणमच्युतम् आविर्देव प्रत्यक्षं दत्त्वमसि त्वमेव केवलं दत्तासि त्वमेव केवलं दत्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं कृतं वच्मे सत्यं वच्मे अवत्वम् अवकारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवचोर्धात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं जिन्मयः त्वमान्नमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दात्तेजोऽसि त्वं प्रत्यक्षं ब्रह्मासि ज्ञानमयोऽसि सर्वं जगदिदं दत्तो जायते सर्वं जगदिदं दत्तस्तिष्ठति सर्वं जगदिदं त्वजयमेक्षति सर्वं जगदिदं परिप्रच्यते त्वं भूमिरापो नरो निलोदः त्वं चत्वारि वाक्पदानि त्वं गृहत्रयाधीतः त्वमवस्थात्रयाधीतः त्वं देहत्रयाधीतः त्वं कालत्रयाधीतः त्वं मूलाधारे स्थितोदनित्यं त्वं शक्तित्रयात्मकः वायोगिनोऽध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णस्त्वं रुद्रस्त्वं गस्त्वमग्निस्त्वं वायुस्त्वं सौर्यस्त्वं चन्द्रमा त्वं ब्रह्मगोत्सवस्तुवरो मनस्वारपरतरः अर्थेन्द्रधनं तारेण रुद्धम् एतत्तपमनस्वरूपम् अकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारस्तान्त्यरूपम् इन्द्रोत्तररूपम् नादसन्धानम् संहितासन्धिः श्रीराणेशविद्या गणगरिषिः यजद्गायत्रे छन्दः श्रीमहागणपतदेवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रदन्ताय धीमहि तन्नो दन्ते प्रचोदयात् एकदन्तं चतुर्हस्तं वाशमङ्कुशधारिणं कृतं जलगं हस्तैर्विभ्राणं मोषकध्वजं रक्तं लम्बोदरं सोत्पकर्णकं रक्तवाससं रक्तगन्धानुयुक्तानिपूरितम् भक्तानुकं दिनं देवं जगत्कारणमच्युतम् आविर्भूतं धरुषादो पुरुषात्परं
एवं ध्यायतु यो नित्यं स योगी योगिनां वरः नमो भ्रातृपदे नमो गणपतये नमः प्रपदपतये नमस्ते अस्तु नम्बूदराजेकनन्दारविघ्नविनाशने नमस्ताय श्रीवरदमूर्तये नमो नमः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं दत्तमसे त्वमेव केवलं गत्तासे त्वमेव केवलं धत्तासे त्वमेव केवलं धत्तासे त्वमेव गर्भं गर्भिणं ब्रह्मासे त्वं साक्षादाप्लादि नित्यं वच्मि सत्यं वच्मि अवत्वं मा अवक्तारम् अवश्रोतारम् अवगातारम् अवधातारम् अवानुजानमवशिष्यम् अवपश्चात्ताद् अवपुरस्ताद् अवोत्तरात्ताद् अवदक्षिणात्ताद् अवदूर्धात्ताद् वाधरात्ताद् सर्वतो मां वाहि वाहि सुमन्ताद् त्वमाङ्गिरस्त्वं जन्मजः त्वमानन्दमयस्त्वं ब्रह्मवयः त्वं सच्चिदानन्दात्मजे जोसे त्वं प्रत्यक्षं ब्रह्मासे त्वं ज्ञानमजा विज्ञानमजोसे सर्वं जगदिदं दत्तो जायते सर्वं जगदिदं दत्तस्तिष्ठते सर्वं जगदिदं वैरमेष्यते सर्वं जगदिदं विप्रत्येते त्वं भूमिरागोऽनुगोऽनुगोऽनुभः त्वं गुणप्रजातीतः वस्त्रप्रजातीतः त्वं देहप्रजातीतः त्वं कालप्रजातीतः त्वं मूलाधारे नित्यं त्वं शक्तिप्रजात्मकः कार्योविरोध्यायन्दनित्यं त्वं ब्रह्मा त्वं विष्णस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वारस्त्वं गौर्यस्त्वं चन्द्रमा त्वं ब्रह्मलोद्भवस्वरो ृद्धमनस्वरूपम् पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चाञ्जरूपम् बिन्दुरुत्तररूपम् नारसन्धानम् सङ्घिरासन्धिः सैषा गणेश विद्या गणकलिः जगद्गायत्रे छन्दः श्रीमहागणपतिर्देवता ॐ गङ्गणपतये नमः एकनन्दाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्दे प्रचोदयात् एकदन्दं जलहस्तं वाचमङ्कुशधारिणं दन्दवर्णं हस्तैर्विभ्राणं मोषकर्थनम् रक्तलम्बोदरं श्रोत्पकर्णकं रक्तपासं रक्तगन्धानुरक्तान्यं रक्तपुष्पैः सुमोदितं रक्तानुकम्पनं देवं जगत्कारणवत्सलम् आगर्भूतं दृष्ट्यालोकृणे पुरुषात्परम् एकं ध्यायतु नित्यं स योगी योगिनां वरः नमो भ्रातपतये नमो गणपतये नमः प्रपदपतये नमस्ते अस्तु नम्बोदराजेकनन्दारविनाशने श्रीवरदमूर्तये नमो नमः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं दत्तमसे त्वमेव केवलं कर्तासे त्वमेव केवलं धत्तासे त्वमेव केवलं हर्तासे त्वमेव सर्वं कल्पितं ब्रह्मासे त्वं साक्षादात्मासि नित्यं त्वं वच्मे सत्यं वच्मे अवत्त्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानमवशिष्यम् अवपश्चात्ताद् अवपुरस्ताद् अवोत्तरात्ताद् अवदक्षिणात्ताद् अवचोद्धात्ताद् अवाधरात्ताद् सर्वतो मां वाहि वाहि समन्ताद् त्वमान्मयस्त्वं चिन्तयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दात्मिके जोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वां ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं दत्तस्तिष्ठते सर्वं जगदिदं दैरमेष्यते सर्वं जगदिदं परिप्रत्येते त्वं भूमिरापो नलो निलोनुभः त्वं दत्कारिकात्वराणि त्वं गुणत्रजातीतः त्ववस्थात्रजातीतः त्वं देहत्रजातीतः त्वं कालत्रजातीतः त्वं मूलाधारे सितोऽसि नित्यं त्वं शक्तित्रजात्मकः त्वां योगिनोऽध्यायन्ति नित्यम् त्वं ब्रह्मा त्वं विष्णस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वारिस्त्वं सौर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभोद्भवस्वरो प्रणादे मोहर्वोच्चार्यवर्णादिनधनन्दरम् अनुस्वारपरदरः अर्ध्येन्दुरसिदं तारेण रुद्धम् एतत्तपमनुस्वरूपम् अकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्यरूपम् बिन्दुरुत्तररूपम् नाभसन्धानम् संहितासन्धे सैषा गणेश विद्या गणकलिः यजुद्गायत्रे छन्दः श्रीमहागणपतिर्देवता ॐ गङ्गणपतये नमः
एकनन्दाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरहस्तं वासमङ्कुशधारिणं ऋतं च वरदं हस्तैर्विघ्राणं मोषकर्षरम् रक्तलम्बोदरं सोत्पकर्णकं रक्तवासकम् रक्तगन्धानुरक्ताङ्गं रक्तवश्वेशोदनम् भक्तानुकम्पनम् एवं जगत्कारणमत्सरम् आविर्भूतं दृष्ट्यादौ विकृते पुरुषात्मनम् एवं ध्याति यो नित्यं स योगी योगिनां वरः नमोऽभ्यातपदये नमो गणपतये नमः प्रमथपदये नमस्ते स्तु लम्बोदराजैकनन्दाविनाशिनेमोत्तरे नमो नमः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं धर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मा नित्यं कृतं वच्मे सत्यं वच्मे अवत्त्वं मां अवभक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानमवशिष्यम् ब्रह्मयःक्षिनान्दाद्रिलोसे त्वं प्रत्यक्षं ब्रह्मासे त्वं ज्ञानमजो विज्ञानमजोऽसि सर्वं जगदिदं तत्त्वा जायते सर्वं जगदिदं तत्त्वस्तिष्ठते सर्वं जगदिदं परिप्रत्येते त्वं भूमिरापोनलो दिनो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमर्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थिनोति नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनोऽध्यायं नित्यं त्वं विष्णुस्त्वं रुद्रस्त्वं दत्तमग्निस्त्वं वायुस्त्वं सौर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभोद्भवस्वरोऽं गणादेवोऽमुच्चार्य वर्णादिधनसरणम् अनुस्वारपरधरः अर्धेन्द्रवचनं तारेण रुद्रं हेरस्तवमनुस्वरूपं गतारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चाञ्जरूपं बिन्दुरुत्तररूपं नादिसन्धानम् सगुंहिरासन्धे दैशागणे च विद्या गणगर्भेद्धारित्री छन्दः श्रीमहागणपतिर्देवता ॐ गङ्गणपतये नमः एकनन्दाय विद्महे वक्रतुण्डाय धीमहि तन्नो नन्दि प्रचोदयात् एकनन्दं चतुरहस्तं वासमङ्कुशधारिणं रतं च वरदमस्तैर्विभ्राणं मूढगर्धरं रक्तं लम्बोदरं सोत्पकर्णकं रक्तवाससं रक्तकण्ठानुरिक्ताङ्गं रक्तपुष्पैः सुभोजनम् भक्तानुकम्बिनं देवं जगत्कारणमच्छलम् आविर्भूतं दृष्ट्यादौ कृते पुरुषात्परम् एवं ध्यातिजो नित्यं स योगी योगिनां वरः नमोऽभ्यातपदरे नमो गणपदरे नमः प्रमदपदरे नमस्ते स्तु लम्बोदरारीकरन्दारविघ्नविनाशिने चतुर्दारि श्रीवरदमोत्तरे नमो नमः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं दत्तमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं धर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मादिनित्यं कृतं वच्मे सत्यं वच्मे अवत्त्वं माम् अवभक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवभ्रष्टात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्धात्तात् अवाचरात्तात् सर्वतो मां पाहि पाहि संसार त्वमयस्त्वं जिह्मजः त्वमानन्दमयस्त्वं ब्रह्मजः त्वं सच्चिदानन्दात्मने जोऽसि त्वं प्रत्यक्षं ब्रह्मासे त्वमज्ञानमजो विज्ञानमजोऽसि सर्वं जगदिदं तत्त्वा जायते सर्वं जगदिदं तत्त्वस्तिष्ठते सर्वं जगदिदं वैरवेष्ठते सर्वं जगदिदं परिप्रत्येते भूमिरापो नरो दिनो नभः सञ्चत्तारिवात्मकाले गुणत्रयातीतः समवस्थात्रयातीतः सन्देहत्रयातीतः सङ्कालत्रयातीतः सम्मूलाधारस्थितोऽसि नित्यं संशक्तित्रयात्मकः ूपम् अकारो मध्यमरूपम् अनुस्वारश्चाद्यरूपम्
इंद्रोत्तरलोकम् नारसंधानम् समुहितासंधे सैषाग्नेश विद्या निजगायत्रे छन्दः श्री महागणपतिदेवता ओं गणपतये नमः एकवार विद्युन्दाय धीमहि एकदंडतरहस्तं वाशमंकुशधारिणं दुदंडवरदं हस्तैर्विभ्राणं मोषकद्गदं रक्तकलम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुरक्ताङ्गं रक्तपुष्पैः सुलोचनं रक्तारुण्यमहेरुण्यकत्कारणमक्षणम् आविर्भूतञ्जष्ट्यादौकृते पुरुषात्परम् एवं ध्यावितजालित्यं सुयोगी लोकिनां परः अभोप्रादपदले नमो प्रमदले नमः प्रमदपदले नमस्ते स्फुरम्बोदराणि गणपादविघ्नविवारणे गुरुकारे नमो नमः ॐ नमस्ते गणपतये त्वमेव केवलं भर्तासि त्वमेव तत्त्वं गर्भिणं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् कृतं वच्मे सत्यं वच्मे वक्तुं वा वक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुदारम् अवदिश्यम् अवपश्चात्ताद् अवपुरस्ताद् अवोत्तरात्ताद् अवदक्षिणात्ताद् अवचोत्थात्ताद् अवाधरात्ताद् सर्पदो मां वारिपाहितुङ्कारङ्गाङ्गमेस्तुं जिन्मयः आनन्दमिनस्त्वं ब्रह्ममिनः त्वं सच्चिदानन्दाग्नेजोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमजो विज्ञानमजोऽसि सर्वं जगदिदं सत्त्वजायते सर्वं जगदिदं सत्त्वस्तिष्ठते सर्वं जगदिदं वैरमेष्यते सर्वं जगदिदं विप्रच्यते त्वं भूमिरापो नरो निरो नभः त्वं चत्वारिपरापरादि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्वजातीतः त्वं कालत्वजातीतः त्वं मूलाधारस्थिरोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वायोगिनोद्धारिन्दनित्यं त्वं ब्रह्मा त्वं विष्णस्त्वं रुद्रस्त्वमिन्द्रस्त्वमज्ञस्त्वं वायुस्त्वं ओमयस्त्वं चन्द्रमास्त्वं ब्रह्मगोद्भवस्वरोऽं गणादीन् पूर्वमुच्चार्यगणादीन्द्रमन्दरम् अनुस्वारःपरधरः अर्धेन्दुरसिदं तारेण रुद्धम् एरन्दमनुस्वरूपं पूर्वरूपं सकारोमध्यमरूपम् अनुस्वारश्चान्त्यरूपम् इन्द्ररूपं नारसंधानं संहितासन्धे वैशाग्ने विद्या गणगर्जे निजगायत्रीसन्दः श्रीमहागणपतिर्देवता ॐ गङ्गणपतये नमः एकनन्दाय विद्महे उत्कनन्दाय धीमहि तन्नोदन्त्यं प्रचोदयात् एकनन्दं चतुरहस्तं वाचमं गृधारणम् रक्तलम्बोदरं सोत्पकर्णकं रक्तवासं रक्तग्रन्थाविरुक्ताङ्गं रक्तपुष्पैः सुपूरितम् भक्तारकम्बिनं देवं जगत्कारणवचनम् आविर्भूतं दर्प्यालोकृगदे पुरुषात्परम् एवं ध्यायतयो नित्यं सयोगी योगिनां परः अमाभ्रातपदले नमो गणपतये नमः प्रमदपदले नमस्ते स्तुलम्बोदरादिकरन्दाविघ्नविनाशने श्रीवरदमोक्तये नमो नमः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं भर्तासि त्वमेव सर्वं गन्तिरं ब्रह्मासि त्वं साक्षादात्मा नित्यं कृतं वच्मि सत्यं वच्मि अवक्तुं वाक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुदानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोद्धात्तात् अवासनात्तात् सर्वतो मां पाहि पाहितमुङ्कार ॐमयस्त्वं चिन्विदः अवानन्दमिदस्त्वं ब्रह्मणयः त्वं सच्चिदानन्दाब्दिरे जोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमजो विद्यानमजोऽसि सर्वं जगदिदं तत्त्वजायते सर्वं जगदिदं वैरमेष्यते सर्वं जगदिदं विप्रच्यते त्वं भूमिरापो नरो निरो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थिरोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वायोगिनोऽध्यारिन्दनित्यं त्वं ब्रह्मा त्वं विष्णस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वारिस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मगोद्भुवस्वरोऽं गणादिं पूर्वमुच्चार्यवर्णादिं चतरन्तरम् अनुस्वारःपरतरः अर्थेन्दुरसिदं कारेण रुद्धम् एतत्त्वमनुस्वरूपम् अकारः पूर्वरूपम् अकालो मध्यमरूपम् अनुस्वारश्चाञ्जरूपम्
बिंदुरुत्तररूपं नारसंधानं संभिरासंते सैषा गणेश विद्या गणकविधे त्रिदुर्गायत्रे छन्दः श्री महागणपतिर्देवता ओं गंगणपतये नमः एकलंगार विद्महे वक्रतुंगार धीमहि तन्नो दुंदिः प्रचोदयात् एकलंगं चतुरहस्तं वासवं कुशधारिणं कृदण्डभरतं हस्तैर्विभ्राणं मोषगद्धरं रक्तं लंबोदरं सोत्पकर्णकं रक्तपाशनं रक्तगन्धामृतांगं रक्तपुष्पैः सुबोलितं भक्तानुगुण्यनं देवं जगत्कारणमच्युतम् ओं नमस्ते गणपतये त्वमेव प्रत्यक्षं दस्वपसे त्वमेव केवलं गत्तासि त्वमेव केवलं धत्तासि त्वमेव केवलं भक्तासि त्वमेव सत्त्वं कल्पितं ब्रह्मासि ॐ नारक्षारात्मा दृत्यं विदुं वच्मि सत्यं वच्मि अवत्त्वं मां अवश्लोकारम् अवधातारम् अवधातारम् अवालोचारमवशिष्यम् अवपश्चात्ताद् अवपुरस्ताद् अवोत्तरात्ताद् अवदक्षिणात्ताद् अवचोद्धात्ताद् अवाधरात्ताद् सर्वतो मां पाहि पाहि समन्ताद् त्वङ्गाङ्गमयस्त्वं जिन्मयः त्वमाङ्गमयस्त्वं ब्रह्मवयः त्वं प्रत्यक्षं ब्रह्मासि त्वमज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठते सर्वं जगदिदं दैयजमेश्वरि सर्वं जगदिदं दरिप्रत्येते त्वं भूमिरापो नलो निलो नभः त्वं चत्वारिवात्मधानि त्वं गुणत्रयातीतः तमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितो नित्यं त्वं शक्तित्रयात्मकः सान्योगिनोध्यानन्दनित्यं त्वं ब्रह्मास्त्वं व्यक्तस्त्वं रुद्रस्त्वं इन्द्रस्त्वमग्निस्त्वं वायुस्त्वं धौर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरोम् गणादीं पूर्वमुच्चार्य वर्णादीरन्तरम् अनुस्वारकरः अभ्येन्दुरजलम् तारेण रुद्धम् एतत्तमोऽनुस्वरूपम् गकारपूर्वरूपम् अकारोमध्यमरूपम् अनुस्वारश्चारान्त्यरूपम् बिन्दुरुत्तररूपम् नारसन्धानम् सुमिरासन्धेः सैषा गणेशविद्या गणगर्जे विदर्गायत्रये छन्दः श्रीमहागणपतिर्देवता ॐ गङ्गणपतये नमः एकलङ्कार विद्महे वक्रलङ्काय धीमहि तन्दादन्दप्रचोदयात् ैर्विभ्राणं मोषगद्धरं रक्तं लम्बोदरं सोत्पकर्णकं रक्तवासदं रक्तगन्धामृतांगं रक्तपुष्पैः सुबोलितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतं ताभिर्भूतं दृष्ट्यालोकृतेः पुरुषात्परम् एवं ध्यायतियो नित्यं सुरयोगी योगिनां परः नमो व्रातपदने नमो गणपदने नमः प्रवदपदने नमस्ते स्वम्बोदरायैकन्दारविघ्नविनाशने श्रीमदमोदकले नमो नमः ॐ नमस्ते गणपतये त्वमेव केवलं गत्तासि त्वमेव केवलं धत्तासि त्वमेव केवलं भक्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मा नित्यं कृतं वच्मि सत्यं वच्मि अवभक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुजानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोद्धात्तात् अवाधरात्तात् सर्वलोमान् पाहि पाहि समन्तात् तुङ्गाङ्गमयस्त्वं जिन्मयः तुमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाग्ने ज्योति त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वन्दगरिदं तत्त्वजायते सर्वन्दगरिदं तत्त्वस्तिष्ठते सर्वन्दगरिदं दैतरमेष्यति त्वं भूमिलापो नलो निलो नः त्वं चत्वारि वाक्षराणि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वायोगिनाध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्टस्त्वं रुद्रस्त्वं इन्द्रस्त्वमज्ञस्त्वं वायुस्त्वं धौर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरो गणादीं पूर्वोच्चार्य वर्णादीं कृतमन्दरम्
मूलाधारस्थितौ नित्यं
ृद्धेन्द्रशिलेरस्तपमस्वूपम ककारो मध्यम रूपम अनुस्वारस्कान्य रूपम इंद्रोत्तर रूपम नारसंधान कुंभिरा सुंदे श्रीनागणे विद्या गणगलते विजृत्कारित्रे छंदः श्री महागणपतये वदा ओम गंगणपतये नमः एकदंडाय विद्महे वक्रतुण्डाधीमहि दंडोदंडे प्रयोजनाद एकदंडं चतुर्हस्तं वाचमं सुधारिणं तदंडवरं हस्तैर्विभ्राणकोटलद्वयं लंबोदरं सूर्पघर्णकं रक्तवाहकं रक्तगंधावलिद्धाकं रक्तपुष्पैः सुपूरितं भक्तानकं गिरं देवं जगत्कारणमचलम् आगच्छोऽहं दृष्ट्यादो प्रकृतेः पुरुषात्मनम् एवं ध्यायो नित्यं स योगी योगिनां सह नमोऽग्रापदले नमः गणपतये नमः प्रभुपदये नमस्ते अस्तु लम्बोदराणि गंगाविघ्नविनाशने प्रदाश्रीपदमोत्तरे नमो नमः ॐ नमस्ते गणपतये तमेव प्रत्यक्षं दत्तमसे तमेव केवलं गत्तासे तमेव केवलं धत्तासे तमेव केवलं धत्तासे तमेव दर्पं गम्भीरं ब्रह्मासे तं साक्षात्मा नित्यं इदं वच्मि सत्यं वच्मि सत्यं वान् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् वालोचारम् अवशिष्यम्
तम ब्रह्मास्तम विष्टस्तम रुद्रस्तम ग्रस्तम अग्निस्तम वायुस्तम धौर्यस्तम चंद्रमास्तम ब्रह्मभूतस्तु वरो गणारीं पूर्वमुच्चार्य वर्णारिन्दधरन्तरम् अनुसारपरधरः अर्धेन्द्रशिरम् नारायणरुद्धम् एतत्तमनस्वरूपम् ककारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारकान्त्यरूपम् बिन्दुरुत्तररूपम् नारसन्धानम् समुहिता सन्धिः श्रीनारायणे च विद्या गणगणे सन्दः श्रीमहागणपतिर्देवता ॐ गणपतये नमः एकदन्तारे वक्रतुण्डाय धीमहि तन्नानन्दप्रचोदयात् एकदं तञ्चकुलसंवासकं कुलधारणं कृतञ्जलमस्ते विद्धाशमोचकद्धरम् रक्तम् स्वोपकर्णकं रक्तवासनं रक्तरन्धानलिप्ताङ्गं रक्तपुष्पये सुवोलितम् ప్రత్యక్షంతత్వసేవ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 
अवश्रोतारम् अवधातारम् स्वानन्दमयस्त्वं ब्रह्मवरः त्वं सच्चिदानन्दाद्विरेजोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदं तत्त्वो जायते सर्वं जगदं तत्त्वस्तिष्ठते सर्वं जगदं वैरवेष्यति सर्वं जगदं परिप्रत्येते त्वं भूमिरापो नलो विनो नः त्वं चत्वारिवात्मदाने त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितो नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनोऽध्यानञ्च नित्यं त्वं ब्रह्मा त्वं विश्वस्त्वं रुद्रस्त्वं रक्तमध्यस्त्वं वायुस्त्वं गोव्यस्त्वं ब्रह्मभोद्भवस्व वरो गणादेवं गोर्णमुच्चार्य वर्णानन्दगन्धरम् अनुस्वारप्रदनः अर्थेन्द्रोचितम् ेदत्तमनुस्तलोकम्भमुस्वारस्यान्द्रलोकम्भमुस्वारस्यान्द्यलोकम्नारस्सन्धानम्सन्धिरासन्धे ेदन्दानन्दोदनादयेकनन्दङ्गतरसंवासमुपदधारणम् ेदन्दानन्दः ेहत्रयातीतःकालत्रयातीतःमूलाधारस्थितोऽस्ति नित्यम् ेदन्दानन्दोदनादयेकनन्दङ्गतरसंवासमुपदधारणम्
रक्तंगम बोधनम सौरकरणकम रक्तवासदम रक्तनंदानृतांगम रक्तपुष्पय सुबोलनम रक्तारकम जनम देवम जगत्कारणवत्सलम आविर्भोरुन्दरत्यारोपृतेपुरुषात्परम् एवं ध्यायतिलोरित्यं सलोकी लोकिनां परः ओम अफलाष्पायाश्च पुष्पिणेः बृहस्पति प्रदोदास्तानो मंदं संहनस्ता ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं दत्तमसे त्वमेव केवलं कर्तासे त्वमेव केवलं धर्तासे त्वमेव केवलं धर्तासे त्वमेव सर्वं कर्मिदं ब्रह्मासे त्वं साक्षादात्मा नित्यं इदं वच्मि सत्यं वच्मि अवत्वं वाहोक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवादवदानमवशिष्यम् अवपश्चात्तात् अवप्रस्थात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोत्थात्तात् अवादरात्तात् सर्वलोमां बाहि बाहि सभुन्तात् तुम्बांगमस्तं जन्मजः तुमानं समयसुन्दरं भजतः तुम सच्चिदानन्दे तुम प्रत्यक्षं ब्रह्मासे मज्जाग्रहुज्जाग्रहे सर्वजगदं तत्त्वजाते सर्वजगदं तत्त्वशिष्ये सर्वजगदं नैरमेश्वरे सर्वजगदं परिप्रत्येदे तुम भोम्यापानुवादिनामकः तुम चत्तारकाले तुम गणत्रयादेतः तुम उपस्थात्रयादेतः तुम नेहत्रयादेतः तुम गात्रयादेतः तुम मूलाधारस्थिलोकरित्यागम् ोकमस्तरूपम ृत्तापुष्पयेन ब्रह्मासे तं साक्षादात्मा नित्यं कृतं वच्मि सत्यं वच्मि अवत्वं वाहोक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवादवदानम् अवशिष्यम् अवपश्चात्तात् अवप्रस्थात् अवोत्तरात्तात् अवदक्षिणात्तात् अवदोर्ध्वात्तात् अवाधात्तात् सर्वतो मां पाहि पाहि सन्तार ङ्गान्मयस्तं जन्मजः त्वानन्दमयस्तं ब्रह्मविदः त्वमुदज्जिलानन्दाद्रीजोऽसि त्वं प्रत्यक्षं ब्रह्मासे तज्ज्ञानमयो विज्ञानमजोऽसि सर्वं जगदं तत्त्वराधते सर्वं जगदं तत्त्वस्तिष्ठते सर्वं जगदं नैरमेश्वरे सर्वं जगदं परिप्रत्येदे त्वं भूमिलापोनिलोदिलोमुखः त्वं चत्रायवाहकराधि त्वं गृहत्रयाधीतः त्वमस्थात्रयाधीतः त्वं देहत्रयाधीतः त्वं गालत्रयाधीतः त्वं मूलाधारस्थिलोकनित्यं त्वं शक्तित्रयाधीतः ोपम ृत्तारीमहे चतुर्हस्तम्
Thank you.